श्रीस्तोत्रम् अग्रिपुराणे पुष्कर उवाच राजलक्ष्मी स्थिरत्वाय यतेन्द्रेण पुराश्रयः स्तुतिकृता तथा राजा जयार्थं स्तुतिमाचरेत्। इन्द्र उवाच नमस्ये सर्वलोकानां जननीमब्धिसम्भवां श्रियमुन्निद्र पद्माक्षीं विष्णुवक्षस्थलस्थितां त्वं सिद्धिस्त्वं स्वदा स्वाहा सुधां त्वं लोकपावनी संध्या रात्रि प्रभा भूर्तिमेधा श्रद्धा सरस्वती यज्ञविद्या महाविद्या गुह्यविद्या च शोभने आत्मविद्या च देवी त्वं विमुक्तिफलदायिनी आन्वीक्षिकी त्रयी वार्ता दण्डनीतिस्त्वमेव च सौम्या सौम्ये जगद्रूपैस्त्वयेतदेवी पूरितं का त्वन्या त्वामृते देवी सर्वयज्ञमयं वपुः अद्यास्ते देवदेवस्य योगिचिन्त्यं गदावृतः त्वया देवी परित्यक्तं सकलं भुवनत्रयं विनष्टप्रायमभवत् त्वयेदानीं समेदितं दाराः पुत्रास्तथागारं सुह्यधान्यधनादिकं भवत्येतन्महाभागे नित्यं त्वदीक्षणा नृणां शरीरारोग्यमैश्वर्यं मरिपक्षक्षयः सुखं देवी त्वदृष्टिदृष्टानां पुरुषाणां च दुर्लभं त्वम् अम्बा सर्वभूतानां देवदेवो हरिः पिता त्वयैतद्विष्णुर्ना चाम्ब जगद्व्याप्तं चराचरं मानं कोशं तथा गोष्ठं मा गृहं मा परीक्षदं मा शरीरं कलत्रं च त्वजेताः सर्वपावनी मा पुत्रान् मा सुह्यद्वर्गान् मा पशून् मा विभूषणं त्वचेता मम देवस्य विष्णोर्वक्षस्थललालये सत्त्वेन सत्यशौचाभ्यां तथा शीलादिभिर्गुणैः त्यजन्ते ते नराः सद्यः सन्त्यक्तता ते त्वयामले त्वयावलोकिताः सद्यः शीलाद्यैरखिलैर्गुणैः कुलैश्चैर्यश्च युज्यन्ते पुरुषा निर्गुणा अपि स श्लाघ्यः स गुणी धन्यः स कुलीनः स बुद्धिमान् स शूरः स च विक्रान्तो यस्वत्या देवी वीक्षितः सैद्यो वैगुण्यमायान्ति शीलाद्याः सकला गुणाः परात्मुखी जगत्वात्री यस्य त्वं विष्णुवल्लभे न ते वर्णयितुं शक्ता गुणान् दिज्ञापि वेदसः प्रसीद देवी पद्माक्षी मा स्वां स्याच्चीः कदाचन। पुष्कर उवाच एवं स्तुता ददौ श्रीश्च वरमिन्द्राय चेप्सितम् सुस्थिरत्वं च राज्यस्य सङ्ग्रामविजयादिकं स्वस्तोत्रपाठश्रवणकर्तॄणां भुक्तिमुक्तिदं श्रीस्तोत्रं सततं तस्मात् पठेद्य शृणुयान्नरः इति अग्रिपुराणे सप्तत्रिदंशदधिकद्विशततमोऽध्याये श्रीस्तोत्रम्।